अथ पंचम सर्ग सर्वां पूर्वमियं येषा मासीत् कृत्स्ना वसुंधरा प्रजापति मुपादाय नृपाणां जयशालिनां येषां च सगरो नाम सागरो येन खानितः षष्टिपुत्र सहस्राणि यम यान्तं पर्यवारयन् इक्ष्वाकुणामिदं तेषां राज्ञां वंशे महात्मनां महादुत्पन्नमाख्यानां रामायणमिति श्रुतं तदीदं वर्तयिष्यावः सर्वं निखिलमादितः धर्मकामार्थसहितं श्रोतव्यमनसूयता कौसलो नाम मुदितः स्फीतो जनपदो महान् निविष्टः सरयूतीरे प्रभुतो धनधान्यवान् अयोध्यानाम नगरी तत्रासिल्लोकविश्रुता मनुनामानवेन्द्रेण यापुरी निर्मिता स्वयं आयता दश च द्वे च योजनानि महापुरी श्रीमती त्रीनि विस्तीर्णा सुबिभक्ता महापथा राजमार्गेण महता सुबिभक्तेन शोभिता मुक्तपुष्पावकीर्णेन जलसिक्तेन नित्यशः तां तु राजा दशरथो महाराष्ट्रविवर्धनः पूरीमावासयामास दिवि देवपतिर्यथा कपाटतोरणावतीं सुबिभक्तान्तराणनां सर्वयन्त्रायुधवती मूषितां सर्वशिल्पिभिः सूतमागध्यसम्बाधां श्रीमती मतुलप्रभां उच्चाट्टलब्धजवतीं सतघ्निशतसङ्कुलां वधूनाटकसङ्घैश्च संयुक्तां सर्वतः पुरीं उद्यानाम्रवणोपेतां महतीं सालमेखलां दुर्गगम्भीरपरिखां दुर्गामण्येर्दुरासदां वाजीवारणसम्पूर्णां गोभीरुष्ट्रैः खैरस्तथा सामन्तराजसङ्घैश्च बलिकर्माभिरावृतां नानादेशनिवास्यैश्च वण्विग्भरूपशोभितां प्रासादैः रत्नविक्रीतैः पर्वतैरिव शोभितां कूटागारैश्च सम्पूर्णा मीन्द्रस्यैवामरावतीं चित्रामष्टापदाकारां वरनारीगणायुतां सर्वरत्नसमाकीर्णां विमानगृहशोभितां गृहगाढामविच्छृन्दां समभूमौ निवेशितां शालितण्डुलसम्पूर्णा भिक्षुकाण्डदरौषधां दुन्धुभिर्भिर्मृदङ्गैश्च वीणाविहीपणवैस्तथा नादितां भृशमत्यर्थं पृथिव्यां तामुनुत्तमां विमानमिव सिद्धानां तपसाधिगतं दिवि सुनिवेशितवेश्मान्तं नरोत्तमसमावृन्तां ये च वाणीर्न विध्यन्ति बिभिक्तमत्परायणं शब्दवेद्यं च विततं लघुहस्ताविशारदः सिंहव्याघ्रवराहाणां मत्तानां नदतां वनैः हन्तारो निशितैः शस्त्रैर्बलाद्बाहुबलैरपि तादृशानां सहस्रैस्तामभिपूर्णा महारथैः पूरीमावासयामास राजा दशरथस्तदा तामग्निभिर्गूणबद्भिरावृतां द्विजोत्तमैर्वेदषडङ्गपारगैः सहस्रदैः सत्यरथैर्महात्मभिः महर्षिकल्पैर्ऋषिभिश्च कैवल्यैः इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चमः सर्गः।